ओम श्रौत्रार्हन्ति चणैर्गुण्यैर्महर्षिभिर्हृदिवं तोष्टुय्यमानोऽप्यगुणो विभुर्विजयतेतरां पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। नमः सर्वेभ्यः श्रोतृभ्यः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र अदादिप्रकरणं पठन्तः स्मः। प्रकरणस्यास्य अस्माकं क्रमे तृतीयः पाठः गतपाठः प्रवृत्तः। अस्मिन् तृतीये पाठे तत्र सर्वादौ दुःप्रपूरणे इति धातोः तत्र लुङि आत्मनेपदीरूपाणि अधुक्षता इत्यादीनि दृष्टानि। प्रकृते लुग्वादुः लिह गुहामात्मनेपदेन्ते इत्यनेन सूत्रेण तत्र लुक् पक्षे तथा ध्वं वहिषु लङ्वदपि रूपाणि भवन्ति इति उक्तम्। तानि अपि रूपाणि सर्वाणि अस्माभिः दृष्टानि। ततः दिह उपचये इति धातुः पठितः। उपचयः नाम वृद्धिः भवति इत्युक्तं। लिह आस्वादने इति धातुः पठितः। लेढि लीढः लिहन्ति इत्यादीनि रूपाणि पठितानि। लेक्षि लीढे लिक्षे लीढ्वे लीढ्वे लेढु लीढां लीढि लेहानि अलेट अलिक्षत् इत्यादीनि अन्यानि रूपाणि अपि सर्वाणि साधितानि। तदनन्तरं चक्ष्यः ख्याय इति धातुः अग्रे पठितः। तत्र क्षन्तव्यः चक्षिं व्यक्तायां वाचि इति धातुः अग्रे पठितः। पठ्यमानश्च वर्तते। अयं धातुः तत्र ङित्वात् आत्मनेपदी भवति, परन्तु तत्र उक्तं यत् वा लिटि लिटि विकल्पेन एषः आदेशः भवति। भाष्यकारमते तु तत्र शस्य यो वा नाम क्षाय वस्तुतः आदेशः भवति, तस्य शकारस्य स्थाने यकारः विकल्पेन भवति इति भाष्यकारेण उक्तं वर्तते इति तत्र अस्माभिः पठितं। ततः ख्यायादेशपक्षे क्षायादेशपक्षे उभयथापि रूपाणि अस्माभिः अत्र दृष्टानि। तत्र लुङि कश्चन विशेषः उक्तः। अस्यति व्यक्तिख्यातिभ्योम् इति। अस्यत्यादिभ्यः परतः विद्यमानस्य चिलेः अनादेशः भवति इत्युक्तम्। एवं खलु। अतः अस्य सूत्रस्य अर्थः एव केवलः अस्माभिः तत्र पठितः। अस्य तत्र उदाहरणे समन्वयनं तु अस्माभिः कर्तव्यं वर्तते। तत्र गतपाठस्य अन्ते व्याख्यायाः पङ्क्तयः इत्थमासन्। तत्र उक्तं यत् चक्षीतेति आशीर्लिङि ख्यादेशस्य शस्य यत्वपक्षे आह ख्यायात् ख्येयादिति वान्यस्य इत्येत्वविकल्पः शस्य यत्वाभावपक्षे आह क्षायात् क्षेयादिति। लुङि तर्हि लुङि चिलेः सिचि प्राप्ते अस्य विभक्तिख्यातिभ्यों चिलेः सिच् इत्यतः चिलेरित्यनुवर्तते तदाह एभ्यश्चिलेरिति इति सूत्रार्थः तु अस्माभिः दृष्ट एव आसीत्। तत्र इदानीम् इतः अग्रे लुङि यानि रूपाणि भवन्ति तानि साधनीयानि वर्तन्ते। कथयति मूले अख्यत् परस्मैपदपक्षे ख्यायादेशपक्षे च कथयति अख्यत् यतो ङित्वात् उभयपदित्वं भवति इति वयं जानीमः।
आम्, अपि च एतेनैव अदादिप्रकरणस्यास्य अस्माकं क्रमे एषः चतुर्थः पाठः आरब्धो भवति। एवं खलु? आम्, अत्र कथयति अग्रे व्याख्याता अख्यत् अख्यतेति कथयति यत्त्वपक्षे रूपं यत्त्वपक्षे इदं रूपद्वयं भवति इति भावः। सम्यक्। अतः नाम तत्र क्षाय इति रूपं भवति, क्षाय इति आदेशः भवति, परन्तु तस्य शकारस्य यकारादेशः विकल्पेन अपि एकवार्तिकमाध्यमेन अस्माभिः यः पठितः तदत्र उच्यते। अतः परस्मैपदपक्षे अख्यत् अख्यताम् अख्यन् अख्यः अख्यतम् अख्यत अख्यम् अख्याव अख्याम। सम्यक्। तदनन्तरं लुङ्लकारे तत्र नाम लुङ्लकारे एव आत्मनेपदपक्षे ख्यायादेशपक्षे एव अख्यता अख्येताम् अख्यन्त अख्यथाः अख्येताम् अख्यध्वम् अख्ये अख्यावहि अख्यामहि इति एवं रूपाणि भवन्ति। सम्यक्। अग्रे कथयति आल्लोपः नाम आ इत्यस्य लोपः भवति। ञित्वात् उभयपदित्वात् आत्मनेपदे अपि रूपं तदेव अख्यता इति अनयोः विषये इदमुक्तम्। अग्रे कथयति क्षादेशपक्षे परस्मैपदपक्षे त्वाः नाम क्षादेशपक्षः तत्रापि परस्मैपदम् इति अवान्तरपक्षः अक्षासीत् इत्यस्ति खलु मूले प्रदत्तं। कथयति अङ्विधौ ख्यातीति यकारनिर्देशात् यत्त्वाभावपक्षे अङ् न भवति इति, किन्तु आदन्तलक्षणौ सगिटौ भवतः अक्षासिष्टाम् इत्यादि। कथं रूपाणि? अक्षासीत् अक्षासिष्टाम् अक्षासिषुः। एवं खलु? अक्षासीः अक्षासिष्टम् अक्षासिष्टा अक्षासिषम् अक्षासिष्व अक्षासिष्म। सम्यक्। अग्रे कथयति अक्षास्ता कथयति आत्मनेपदे लुङिरूपम् अक्षासाताम् इत्यादीनि। तर्हि प्रकृते तदेव नाम अक्षास्ता इति मूलरूपं दत्तं खलु। अक्षास्ता अक्षासाताम् अक्षासत अक्षास्थाः अक्षासाताम् अक्षाध्वम् अक्षासि अक्षास्वहि अक्षास्महि इति एवं रीत्या इमानि रूपाणि ज्ञेयानि। अग्रे लृङ्लकारः अस्ति, तस्य परस्मैपदपक्षे कथयति अख्यास्यत्। अयमपि तत्र आर्धधातुकुलकारः एव, अतः ख्यायादेशविकल्पः नाम एकस्मिन् पक्षे ख्याय एकस्मिन् पक्षे क्षाय इति। अतः ख्यायादेशपक्षे परस्मैपदपक्षे कथयति अख्यास्यत्। अन्यानि रूपाणि अख्यास्यत् अख्यास्यताम् अख्यास्यन् अख्यास्यः अख्यास्यतम् अख्यास्यत अख्यास्यम् अख्यास्याव अख्यास्याम। ततः आत्मनेपदपक्षे कथयति अख्यास्यत अख्यास्येताम् अख्यास्यन्त अख्यास्यथाः अख्यास्येधाम् अख्यास्यध्वम् अख्यास्ये अख्यास्यावहि अख्यास्यामहि। इदानीं क्षायादेशपक्षे कथयति अक्षास्यत्। खरिचेत्यनेन खकारस्य ककारः भवति खलु, तदपि न विस्मर्तव्यम्। अक्षास्यत् अक्षास्यताम् अक्षास्यन् अक्षास्यः अक्षास्यतम् अक्षास्यत अक्षास्यम् अक्षास्याव अक्षास्याम। आत्मनेपदपक्षे अक्षास्यत अक्षास्येताम् अक्षास्यन्त अक्षास्यथाः अक्षास्येधाम् अक्षास्यध्वम् अक्षास्ये अक्षास्यावहि अक्षास्यामहि इति एवं रूपाणि अत्र अवगन्तव्यानि। सम्यक्। अग्रे कथयति वर्जने क्षायनेष्टः। वर्जनार्थेपि अयं भवति इत्युक्तं खलु। अतः वर्जनार्थे क्षाय इति आदेशः नेष्टः वार्तिकमिदं समचक्षिष्ट अवर्जयत् इत्यर्थः लुङिरूपम्।
अचक्षिष्ट अचक्षिषाताम् अचक्षिषत अचक्षिष्ठाः अचक्षिषाताम् अचक्षिष्भुम् अचक्षिषि अचक्षिष्वहि अचक्षिष्महि इति कश्चन विशेषः अत्र उक्तः। नाम अत्र शुद्धस्य एव धातोः रूपाणि भविष्यन्ति। क्व वर्जने अर्थे तत्र क्षाय इति आदेशः न भवति, न च तस्य शकारस्य यकारविकल्पः भवति इति भावः। शुद्धः चक्षधातुः एव वर्जनार्थे प्रयुज्यते इति भावः। अत्र ल्वः रूपं दत्तम्, अन्येषु लकारेषु तु रूपाणि सरलानि उक्तान्येव, तानि च अत्र अवगन्तव्यान्येव। सम्यक्। नाम चक्षते चक्षाते चष्टे चक्षाते चक्षते इत्यादीनि इति भावः। वर्जनार्थे तानि सामान्यतैव भवन्ति रूपाणि इति भावः। सम्यक्। ततः एतद्धातुगतः विशेषः अत्र सम्पन्नः भवति। कोऽयं धातुः? चक्षिं व्यक्तायां वाचि इति पठितः। अग्रे कथयति, अथ पृच्छ्यन्ताः अनुदात्तेतः इत्यस्ति अग्रे। पृच्छ्यन्ताः धातुः नाम अग्रे पृची संपर्चने इति धातुः पठिष्यते। तावत् पर्यन्ताः इमे धातवः, तत्र 30अधिकशततमः धातुः भवति। कः? पृची इति। तावदन्ताः धातवः तत्र इदानीम् अनुदात्तेतः पठ्यन्ते। तर्हि अनुदात्तेत्वस्य किं फलम्? अनुदात्तं यत आत्मनेपदम् इति फलमिति भावः। सम्यक्। ततः कथयति अग्रे, ईर गतौ कम्पने च तत्र 18,000 एष धातुः भवति। कः? ईरा। गत्यर्थकोऽपि वर्तते, कम्पनार्थोऽपि वर्तते। व्याख्याता कथयति पृची सम्पर्चने इत्येतत्पर्यन्ताः इत्यर्थः। ईरगतौ इति सेट्, नाम अयं सेट् वर्तते धातुः। लटः रूपाणि कथयति ईर्ते, मूलेपि अस्ति खलु ईर्ते। अकारस्तु अनुदात्तः भवति, इति संज्ञकत्वाच्च गच्छति। वस्तुतः धातुस्तु रेफान्त एवायम् ईर् इति, एवं खलु। कथयति अग्रे व्याख्याता ईराते ईरते, ईर्ते ईराते ईरते, एवं रूपाणि। शप्तु न भवति, तस्य अधिप्रभृतिभ्यः शपः इत्यनेन लुक् भवति। मध्यमपुरुषस्य कथयति ईर्षे ईराथे ईर्ध्वे, ईरे ईर्वहे ईर्महे इति इमानि रूपाणि भवन्ति। सम्यक्। अग्रे लिटः एकं रूपं कथयति ईराञ्चक्रे। कथयति इजादेशश्च इत्याम्, इजादेशश्च गुरुमतोऽर्थः इत्यनेन आम् प्रत्ययः भवति। ततः कृभुहस्तीनाम् अनुप्रयोगः अपि स्मर्तव्यः। अतः ईराञ्चक्रे ईराञ्चक्राते ईराञ्चक्रिरे ईराञ्चक्रिषे ईराञ्चक्राथे ईराञ्चक्रिढ्ढे ईराञ्चक्रे ईराञ्चक्रिवहे ईराञ्चक्रिमहे। भुवः अनुप्रयोगे ईरां बभूव ईरां बभूवतुः ईरां बभूवुः ईरां बभूविथ ईरां बभूवतुः ईरां बभूव ईरां बभूव ईरां बभूविव ईरां बभूविम इति इत्थं रूपाणि भवन्ति। मध्ये कश्चन शब्दः भवद्भिः श्रुतः स्यात्। सः शब्दः गोमूत्रविसर्जनस्य आसीत्, यतोहि अहम् अस्मिन् समये गोष्ठे उपविष्टः अस्मि। तत्र आङ्ग्लरीत्या 1920 वर्षस्य जुलै मासस्य 23तमः एषः दिनाङ्कः वर्तते। तत्र च 6:03 जातं वर्तते अपराह्णे।
तत्र गोष्ठे उपविश्य अहं पाणिनीयव्याकरणस्य अस्य स्वाध्यायं कुर्वन् अस्मि इति मम सौभाग्यं। गावः मम पुरतः वर्तन्ते, अतः आनन्दम् अनुभवन् अस्मि। भवतु नाम, अयं विषयः किञ्चित् अतिरिक्तः उक्तः। अग्रे गच्छामः। अस् धातोः अनुप्रयोगे तत्र ईरामास ईरामासतुः ईरामासुः, ईरामास ईरामासथुः ईरामास, ईरामासिव ईरामास ईरामासिव ईरामासिम इति असः अनुप्रयोगे रूपाणि। अग्रे गच्छति ईरिता। कथं रूपाणि लुटि? ईरिता, ईरितारौ, ईरितारः, ईरितासे, ईरितासाथे, ईरिताध्वे, ईरिताहे, ईरितास्वहे, ईरितास्महे। सम्यक्। ततः लृटः रूपाणि। लृटः एकं रूपम् अग्रे प्रदत्तं वर्तते, ईरिष्यते इत्यभिज्ञेयं। लृट् लकारे ईरिष्यते, ईरिष्येते, ईरिष्यन्ते, ईरिष्यसे, ईरिष्येथे, ईरिष्यध्वे, ईरिष्ये, ईरिष्यावहे, ईरिष्यामहे। अग्रे लोटः रूपमेकं मूले प्रदत्तं वर्तते, ईरतां। व्याख्याता कथयति ईरताम्। अग्रे च कथयति ईराताम्, ईरताम्। तत्र आत्मनेपदेष्वणतः अदादेशः एवं खलु बहुवचने। ईरताम्, ईराताम्, ईरताम् इति कश्चन विशेषः उच्यमानः अस्ति। ईर्ष्व नाम मध्यमपुरुषस्य एकवचने इदं रूपं भवति। ईर्ष्व, ईराथाम् इत्यभिज्ञेयम्। ईर्ध्वं मूले उक्तं खलु, लोटि मध्यमपुरुषस्य बहुवचने। ईरै, ईरावहै, ईरामहै इति च उत्तमपुरुषे। सम्यक्। अग्रे ऐर्ता इति कथयति, नाम लङ्लकारः भवति। ऐर्त, ऐराताम्, ऐरत। तदेव आत्मनेपदेष्वणतः इत्यनेनैव खलु अदादेशः। आत्मनेपदेषु यः झकारः तस्य अनकारान्तात् अङ्गात् उत्तरस्य अत् इति अयम् आदेशः भवति इत्युच्यते। अनकारात् परस्य आत्मनेपदेषु झस्य अत् स्यात् इति। अनकारात् परस्य इति अवधानं तत्र कर्तव्यं भवति। सम्यक्। अस्तु, अग्रेपि अवधानं कुर्याम। ऐर्त, ऐराताम्, ऐरत, ऐर्थाः, ऐराथाम्, ऐर्ध्वम्, ऐरि, ऐर्वहि, ऐर्महि इति सर्वाणि रूपाणि व्याख्यात्रैः उक्तानि। अग्रे विधिलिङ्लकारः भवति, तस्य रूपं प्रदत्तम् ईरीत। ईरीत, ईरीयाताम्, ईरीरन् मानव। ततः अग्रे ईरीथाः मध्यमपुरुषे एवं खलु। ततः ईरीयाथाम्, ईरीध्वम्, ईरीय, ईरीवहि, ईरीमहि। सम्यक् इत्युक्तम्। ततः आशीलिङ्गकारस्य रूपम् अग्रे प्रदत्तं वर्तते व्याख्यात्रा ईरिशिष्ट। ईरिशिष्ट, ईरिषीयास्ताम्, यतोहि सेट् अयन् धातु इति पूर्वमेव सूचितं खलु। ईरिशिष्ट, ईरिषीयास्ताम्, ईरिषीरन्, ईरिशिष्ठाः, ईरिषीयास्ताम्, ईरिषीध्वम्, ईरिषीध्वम् इण्णन्तं वर्तते। अतः विभाषेटः लिटि अपि स्मर्तव्यः। ईरिषीय, ईरिषीवहि, ईरिषीमहि। ततः लुङः रूपं व्याख्यात्रा दत्तम् ऐरिष्ट। कथं रूपाणि? आटश्च आडजादिनाम् आटश्च इति स्मर्तव्यम्। ऐरिष्ट, ऐरिषाताम्, ऐरिषत, ऐरिष्ठाः, ऐरिषाताम्, ऐरिध्वम्, ऐरिध्वम्, ऐरिषि, ऐरिष्वहि, ऐरिष्महि। सम्यक्। ततः लृङ्लकारः ऐरिष्यत, ऐरिष्येताम्, ऐरिष्यन्त, ऐरिष्यथाः, ऐरिष्येथाम्, ऐरिष्यध्वम्, ऐरिष्ये, ऐरिष्यावहि, ऐरिष्यामहि। सम्यक् इति इमानि रूपाणि अत्र भवन्ति। ततः अग्रे धातुः भवति ईडस्तुतौ इति। अस्य धातोः रूपाणि पठनीयानि वर्तन्ते। तत्र मूलं यदि पश्यामः, तत्र मूले यदि पश्यामः तर्हि
एकं क्रियापदं वर्तते ईटे, एवं खलु। लट्लकारस्य प्रथमपुरुषस्य एकवचने कथयति ईटे, ईटे इति कथयति। तकारस्य ष्टुत्वेन टः, ईड् त, ष्टुत्वेन टः, केन ष्टुनाष्टुः, ईड् ट, डस्य चर्त्वेन ट इति भावः, टकारस्य चर्त्वेन टकारः भवति ईटे इति भवति। द्विवचने कथयति ईडाते, बहुवचने ईडते। मध्यमपुरुषे कथयति ईडसे इति स्थिते सार्वधातुकत्वात् इडागमे प्राप्ते अग्रे उच्यते सूत्रद्वयं। मध्यमपुरुषस्य एकवचने ईडीषे, ईडीषे, ईडिषे इति रूपम् अग्रे वक्ष्यते। ईडिषे, ईडिद्वे, परन्तु अत्र का आपत्तिः प्रकटिता इति चेत् ईडसे इति स्थिते सार्वधातुकत्वात् इडागमे अप्राप्ते, एवमेव सार्वधातुकत्वं भवति ईडागमे अप्राप्ते, न तु प्राप्ते, अप्राप्ते। ईडागमः अपेक्षितः, परन्तु आर्धधातुकस्यैव खलु ईडागमः भवति, परन्तु अत्र सार्वधातुकस्यापि ईडागमः अपेक्षितः। तदर्थं सूत्रम् आरभ्यते किम्, ईशस्से इत्यस्ति अग्रे। सूत्रे द्वे पदे स्तः, ईशः इति एकं पदं, से इति च अपरम्। सूत्रमिदं साप्तमिकं वर्तते, सप्तमाध्यायस्थम्। अतः प्रकृतसूत्रं प्रति इडत्यर्तिव्ययति नाम इत्यस्मात् सूत्रात् इडित्यनुवर्तते। रुदादिभ्यः सार्वधातुके इत्यतः सार्वधातुके इति च अनुवर्तते। अतः कोऽर्थः, वस्तुतः संयुक्तः एव अर्थः अग्रे वक्ष्यते, अग्रिमं सूत्रमपि उक्त्वा मूलकारेण। एतावतः एव सूत्रस्य तु अर्थः भवति ईषधातोः परतः यदि सार्वधातुकसंज्ञकः भवति तर्हि तस्य इडागमः भवति इति। सम्यक्। ततः व्याख्याता कथयति ईडजनोर्ध्वे च सूत्रमस्ति खलु इति। तत्र ईट् इति प्रथमान्तं वर्तते, नैव ईडजनोर्ध्वे च, ईडजनोः, नैव नैव ईडजनोर्ध्वे इति प्रकृते ईडजनोः इति एकं पदं वर्तते, षष्ठीविभक्तेः द्विवचनान्तं, परन्तु पञ्चम्यर्थे अत्र षष्ठी वर्तते। पश्यामः, च इति तु अव्ययं वर्तते, नैव द्वितीयं पदं वर्तते ऊर्ध्वे, ऊर्ध्वे इत्यपि द्वितीयं पदमस्ति। ततः च इति अग्रिमं पदं वर्तते। अस्य तु अव्ययत्वं भवति। सम्यक् कथयति ईडत्यर्तिव्ययतीनां, नैव इडत्यर्तिव्ययतीनाम् इत्यतः इड रुदादिभ्यः सार्वधातुके इत्यतः सार्वधातुके इति च अनुवर्तते। कथयति से द्वे इति लुप्तषष्ठीके, नाम ईशसे इति सूत्रे से ईडजनोर्ध्वे च इत्यत्र ईडजनोः द्वे क्षन्तव्यः, ऊर्ध्वे इति नास्ति, मया दोषः आचरितः। ऊर्ध्वे इति पदं न, द्वे इति पदं, ध्वम् इति भवति खलु, तस्य द्वे इति पदं वर्तते। कथयति इति लुप्तषष्ठीके इत्यभिप्रेत्य सूत्रद्वयं युगपद्व्याचष्टे, नाम पदद्वयमपि लुप्तषष्ठीकत्वं भजते, अतः युगपत् सूत्रद्वयमपि अत्र व्याख्यायमानं वर्तते इति भावः खलु। ईषीडजनामिति मूले पश्यन्तु, ईषीडजनां नाम ईश् ईड् जन् एते धातवः त्रयः ये वर्तन्ते, एतेषां सेद्वे शब्दयोः सार्वधातुकयोः इट् स्यात्। नाम ईड् धातुसम्बन्धः यदि कोऽपि से वर्तते, नाम धासः स्थाने आगतः से, एवमेव नैव ईषधातुसम्बन्धः, एवमेव ईड् धातुसम्बन्धः, एवमेव जन् धातुसम्बन्धः यदि से अथवा द्वे वर्तते, द्वे तत्र बहुवचने आगच्छति खलु, मध्यमपुरुषस्य बहुवचने एत्वं विधाय, एवं खलु। अनयोः सार्वधातुकयोः ईट् स्यात् इत्युच्यते।
कयोः से द्वे शब्दयोः, परन्तु एते से द्वे शब्दौ एतौ तत्र एतद्धातुत्रयसम्बद्धमेव स्यात् इति भावः। तदैव इडागमः इति भावः। कथयति द्वे इत्यस्य पूर्वत्रापकर्षः नाम ईशस्य इत्यत्रापि स्वीक्रियते, अपकृष्यते। से इत्यस्य उत्तरोत्तरानुवृत्तिरिति भावः। इतः द्वे पूर्वसूत्रं प्रति स्वीक्रियते, प्राक्तनसूत्रात् अत्र च से इति अनुवृत्त्या स्वीक्रियते। अतः युगपद् अर्थः इत्थं सूत्रद्वयस्यापि सम्पन्नः भवति इति। अग्रे कथयति प्रत्येकं व्याख्याने तु ईशो द्वे शब्दे परे न स्यात्, ईडजनोः से शब्दे परे न स्यात् इति भावः। यदि पृथक् व्याख्यानं क्रियते तर्हि एषा समस्या उच्यमाना वर्तते व्याख्यात्रा। कथयति ननु तर्हि ईषीडजनां सेद्भयोः इत्येकमेव सूत्रं कुतः न कृतं वा न? जिज्ञासा जायते खलु, सूत्रद्वयं कुतः कृतम्? एकमेव सूत्रं क्रियताम्। सूत्रं कीदृशं भवितुम् अर्हति लाघवं यदि पश्यामः तत् सूत्रमपि प्रदर्शितं, कुतो न कृतम् इत्यतः। अतः कथयति नाम अतः तस्य उत्तरं ददाति, प्रयोजनं कथयति, सिद्धान्तपूर्वकं प्रतिपादयति। कथयति योगविभागो वैचित्र्यार्थः इति। कोऽभिप्रायः? कथयति व्याख्याता से इत्यस्य उत्तरत्रानुवृत्तिः द्वे इत्यस्य पूर्वापकर्षः इति वैचित्र्यद्योतनार्थित्यर्थः। एवं खलु, स्वतन्त्रेच्छस्य महर्षेर्नियन्तुमशक्यत्वादिति भावः। एवं खलु, ऋषेः इच्छा, सः स्वीये शास्त्रनिर्माणे स्वतन्त्रः। अन्यथा ईषीडजनां सेद्भयोः इत्यपि सूत्रं कर्तुं शक्यते स्म इति भावः। भवतु नाम इति कश्चन विचारः उक्तः। अग्रे मध्यमपुरुषस्य एकवचने तावत् रूपम् अधुना उच्यमानं वर्तते। ईडिषे इति कथयति। अग्रे बहुवचनस्य रूपं तु मूले एव दत्तमस्ति। ईडिद्वे, उत्तमपुरुषे ईडे, ईड्वहे, ईड्महे, सम्यक् इति लटोरूपाणि। ईडिध्वम् इत्यत्र कश्चन विशेषः उक्तः वा इति? नैव नैव नैव, ईडिध्वम् इति तु क्वत्यं रूपम् अग्रे वक्ष्यते, भवतु। कथयति लीट् तु ईडाञ्चक्रे इत्यादि। सम्यक्, ईडाञ्चक्रे, ईडाञ्चक्राते, ईडाञ्चक्रुवहे, नैव ईडाञ्चक्रिरे, ईडाञ्चक्रे, ईडाञ्चक्रुषे, ईडाञ्चक्राथे, ईडाञ्चक्रुध्वे च, एवं ईडाञ्चक्रुध्वे, ईडाञ्चक्रे, ईडाञ्चक्रुवहे, ईडाञ्चक्रुमहे। ततः अग्रे उत्तमपुरुषे भवति, नैव, भुवः अनुप्रयोगे भवति ईडां बभूव, ईडां बभूवतुः, ईडां बभूवुः, ईडां बभूवथुः, ईडां बभूविव, ईडां बभूवथुः, ईडां बभूव, ईडां बभूव, ईडां बभूविव, ईडां बभूविम। असः अनुप्रयोगे ईडामास, ईडामासतुः, ईडामासुः, ईडामासिथ, ईडामासतुः, ईडामास, ईडामास, ईडामासिव, ईडामासिम। सम्यक्। ततः अग्रे उच्यते व्याख्यात्रा ईडिता, लुटः रूपम् उच्यते। ईडिता, ईडितारौ, ईडितारः, ईडितासे, ईडितासाथे, ईडिताध्वे, ईडिताहे, ईडितास्वहे, ईडितास्महे। लृटः अपि एकं रूपम् उच्यते। ईडिष्यते, ईडिष्येते, ईडिष्यन्ते, ईडिष्यसे, ईडिष्येथे, ईडिष्यध्वे, ईडिष्ये, ईडिष्यावहे, ईडिष्यामहे। लोटः रूपम् उच्यते। ईटाम्, ईटाम्, ईटाताम्, ईडताम्, ईडिष्व, ईडाथाम्, ईडिध्वम् इत्यत्र ईडिष्व, ईडिध्वम् इत्यत्र कश्चन विशेषः मूले वक्ष्यते।
अस्तु, वदन्नस्ति तदादौ पश्यामः एव, पठामः एव। कथयति ननु ईडिष्व इत्यत्र कथम् इट् से शब्दाभावात्, नाम इडागमः कथं तत्राह एकदेशेति एकदेशविकृतस्य अनन्यत्वात् एकदेशविकृतत्वात् स्वशब्दस्य इति ईडिष्व इति रूपमित्यर्थः। नाम इडागमः अत्रापि भवत्येव इति भावः। सम्यक्। ननु तर्हि ईडध्वम् इत्यत्र कथन्नेट् इति खलु कथयति द्वे स्वरूपापेक्षया ध्वम् इत्यस्य एकदेशविकृतत्वात् इत्यतः विकृतीति मूले पश्यन्तु विकृतिग्रहणेन प्रकृतेः अग्रहणात् एवं खलु विकृतिग्रहणेन प्रकृतेः ग्रहणं न भवति। कथयति प्रकृतिग्रहणे तदेकदेशविकृतस्य ग्रहणं, न तु विकृतिग्रहणे तदेकदेशविकृतायाः अपि प्रकृतेः ग्रहणम् इति कश्चन विशेषः वर्तते। प्रकृतिः का अस्ति? ध्वम् इति अस्ति। द्वे नैव, तत्र किमुक्तं पूर्वम् ईडजनोर्ध्वे च इत्यस्ति खलु। तर्हि तत्र नाम ईडिष्व इत्यत्र तु उक्तं आम्, तत्र किमुच्यते पुनः पठनीयं। से इत्यस्य आमाम् ईडिशे इतः पठनीयं। ननु ईडिष्व इत्यत्र कथमिट् से शब्दाभावः, नाम से इति शब्दः नास्ति खलु। तत्राह एकदेशविकृतस्य, नाम एकदेशविकृतस्य स्वशब्दस्य इति ईडिष्व इति ईडिष्व इति रूपमित्यर्थः। आमामां, नाम अत्र स्व इति वर्तते खलु, स्वाभ्यां वामौ इति भवति खलु। सूत्रे किं प्रयुक्तम्? ईशस्से इत्यस्ति। तर्हि प्रकृते से नास्ति, अत्र स्वे स्व अस्ति, स्व इत्यस्य श्व इति भवति। तर्हि एकदेशविकृतमनन्यवत् इति न्यायः कथमुपतिष्ठते? आं, तत्र से अस्ति, तस्य एकारः अधुना नास्ति, अधुना अत्र व अस्ति, स्व इति अस्ति। नाम व इति विकृतमिव भाति, वा न वा इत्यस्ति। अतः ईडिष्व इति रूपं सिद्ध्यति। ततः कथयति ईडध्वम्, ईड्ध्वं नैव ईढ्वं, क्षन्तव्यम्, ईडध्वम् इति न, ईढ्वम् इत्यत्र कथं नेट्, नाम अत्र इट् कुतो न भवति? द्वे स्वरूपापेक्षया ध्वम् इत्यस्य एकदेशविकृतत्वात्, एवं खलु। ध्वम् इति द्वे इत्यस्य एकदेशविकृतत्वेन स्वीकर्तुं शक्यते खलु। कथयति विकृति इति मूलसमाधानम् उक्तं, विकृतिग्रहणेन प्रकृतेः अग्रहणात् खलु। नाम प्रकृतिग्रहणेन एकदेशविकृतस्य अनन्यवत्वं भवति, वा न वा? नाम प्रकृतिग्रहणेन विकृतेः अपि ग्रहणं भवति, परन्तु विकृतिग्रहणेन प्रकृतेः ग्रहणं न भवति। तर्हि अत्र प्रकृतिः विकृतिः वस्तुतः का? प्रकृतिग्रहणेन विकृतिग्रहणं भवति इत्युक्तं खलु। विकृतिग्रहणेन प्रकृतिग्रहणं न भवति। यथा पूर्वं प्रकृतिः का आसीत्? से। विकृतिः का अस्ति? स्व। अतः तस्याः ग्रहणं भवति। अत्र तु विकृतिः वर्तते ध्वम्, प्रकृतिः का वर्तते? द्वे, एवं खलु। अतः विकृतिग्रहणेन प्रकृतेः अग्रहणात् इत्युच्यते। तस्य प्रकृतिग्रहणे तदेकदेशविकृतस्य ग्रहणं, न तु विकृतिग्रहणे तदेकदेशविकृतायाः अपि प्रकृतेः ग्रहणम् इत्युच्यते। तर्हि प्रकृते सूत्रे तत्र ध्वं नैव ईडजनोर्ध्वे, द्वे च, द्वे इति रूपेण पठितं खलु। तर्हि द्वे इति विकृतिः वर्तते, था सः से, सा तु प्रकृतिरेव वर्तते। द्वे इति विकृतिः वर्तते, अतः मूलतः प्रत्ययः कः भवति? ध्वम् इति भवति।
वा न द्वे इति न भवति। द्वे विकृतिः वर्तते, न तु प्रकृतिः वर्तते। अतः विकृत्या प्रकृतिः न गृह्यते, प्रकृत्या विकृतिः गृह्यते इति अत्र विषयः अवगन्तव्यः। अग्रे गच्छति। पुरुषमानय इत्युक्ते हि अन्धो अनन्धो वा पुरुषः आनीयते। अन्धमानय इत्युक्ते तु अन्ध एव आनीयते, न त्वनन्धः। तथा च ध्वमः एत्वे कृते द्वे शब्दः तेन विकृतेन ध्वम् इत्यस्य प्रकृतिभूतस्य न ग्रहणं नेडिति भावः। सम्यक् इति कश्चन विशेषः उक्तः वर्तते। अयं विचारः कौमुद्यां चिन्तयामि अहं प्रथमतया अस्माभिः सम्मुखीकृतः। यद्यपि तत्र एकदेशविकृतमनन्यवत् इत्ययं विषयस्तु असकृत् अस्माभिः श्रुतः, परन्तु अयं तु विषयः तत्र प्रथमतयैव अस्माभिः नाम कौमुद्याः क्रमानुसारं श्रूयते अत्र आगत्य। अस्तु, एवं तर्हि मध्यमपुरुषः सम्पन्नः। कथं रूपाणि? लोटि ईडिष्व ईडाथाम् ईडिध्वम्। उत्तमपुरुषस्य रूपाणि कथयति व्याख्याता किम्? ईडै ईडावहै ईडामहै इति लोट्लकारः। अधुना लङ्लकारः अग्रे वर्तते, तस्य रूपाणि कथयति व्याख्याता ऐट्टा ऐडाताम् ऐडत ऐट्ठाः ऐडाथाम् ऐढ्वम् ऐडि ऐड्वहि ऐड्महि। सम्यक्। विधिलिङ्गः एकं रूपं कथयति किम्? ईडीत। कथं रूपाणि? ईडीत ईडीयाताम् ईडीरन् ईडीथाः ईडीयाथाम् ईडीध्वम् ईडीय ईडीवहि ईडीमहि। आशीर्लिङ्गः अपि एकं कथयति ईडीशिष्ट। व्याख्याता ईडिशिष्ट ईडिशियास्ताम् ईडिशीरन्। यतोहि अयमपि धातुः सेडेव। ईडिशिष्ठाः ईडिशियास्थाम् ईडिशीध्वम् ईडिशीय ईडिशीवहि ईडिशीमहि। ततः लुङः रूपं कथयति ऐडिष्ट ऐडिशाताम् ऐडिषत ऐडिष्ठाः ऐडिशाथाम् ऐडिध्वम् ऐडिषि ऐडिष्वहि ऐडिष्महि। ततः लृङि ऐडिष्यत ऐडिष्येताम् ऐडिष्यन्त ऐडिष्यथाः ऐडिष्येथाम् ऐडिष्यध्वम् ऐडिष्ये ऐडिष्यावहि ऐडिष्यामहि। सम्यक् इति एवं रूपाणि भवन्ति। अग्रे कथयति ईश ऐश्वर्ये। ईषधातुरीडवत् अर्थात् ईटवत् नाम तत्र ईड् धातुः यः अस्माभिः अधुनैव पठितः तद्वदेव अस्याः धातोः रूपाणि भवन्ति। ऐश्वर्यार्थपरकः। सम्यक्। अत्रापि सर्वत्र अदादौ शपः लुक् तु न विस्मर्तव्यः। सम्यक्। ईष्टे इति एकं रूपं मूले प्रदत्तम् इत्यादि। कथं रूपाणि? ईष्टे ईशाते ईषते आत्मनेपदेष्वनतः। ततः मध्यमपुरुषस्य रूपं मूले प्रदत्तम् ईशिषे। व्याख्याता कथयति ईष्टे इत्यत्र कथयति शस्य पश्चादिना षत्वे ष्टुत्वमिति विशेषः। सम्यक्। अस्तु, अन्यानि रूपाणि अस्माभिः वक्तव्यानि सन्ति। आम्, तत्र मध्यमपुरुषे ईशिषे द्विवचने ईशाथे बहुवचने ईशिध्वेति मूले रूपं प्रदत्तं वर्तते। अन्ये सैद्धान्तिकः विचारः पूर्वदेव। अग्रे उच्यते अग्रे नैव, अग्रे तु आस् धातुः आस इति धातुः वर्तते, परन्तु अस्माभिः अन्यानि रूपाणि अपि अत्र ज्ञेयानि वर्तन्ते। सम्यक्। लिट्लकारे आम् प्रत्ययः भवति, कृभ्वस्तीनामनुप्रयोगश्च भविष्यति। अतः ईशाञ्चक्रे ईशाञ्चक्राते ईशाञ्चक्रिरे ईशाञ्चक्रिषे ईशाञ्चक्राथे ईशाञ्चक्रिध्वे ईशाञ्चक्रे ईशाञ्चक्रिवहे ईशाञ्चक्रिमहे। भुवः अनुप्रयोगे ईशां बभूव ईशां बभूवतुः ईशां बभूवुः ईशां बभूविव ईशां बभूवतुः ईशां बभूव ईशां बभूव ईशां बभूविव ईशां बभूविम। सम्यक्। तदनन्तरं असः अनुप्रयोगे ईशामास ईशामासतुः ईशामासुः ईशामासिथ ईशामासतुः ईशामास ईशामास ईशामासिव ईशामासिम। सम्यक्। अग्रे लुट्लकारः भवति ईशिता ईशितारौ ईशितारः ईशितासे ईशितासाथे ईशिताध्वे ईशिताहे ईशितास्वहे
ईशितास्महे लृट् भवति अग्रे ईशिष्यते ईशिष्येते ईशिष्यन्ते ईशिष्यसे ईशिष्येथे ईशिष्यद्धे ईशिष्ये ईशिष्यावहे ईशिष्यामहे लोटि ईष्टाम् ईशाताम् ईशताम् ईशिष्व ईशाथाम् ईशिध्वम् ईशै ईशावहै ईशामहै लङि ऐष्ट ऐषाताम् ऐषत ऐष्ठाः ऐषाथाम् ऐघ्वम् ऐषि ऐष्वहि ऐष्महि विधिलिङ् लकारे ईशीत ईशीयाताम् ईशीरन् ईशीथाः ईशीयाथाम् ईशीध्वम् ईशीय ईशीवहि ईशीमहि सम्यक् तदनन्तरं अग्रे आशीलिङ्लकारः भवति ईशिशिष्ट ईशिशियास्ताम् ईशिशीरन् ईशिशीष्ठाः ईशिशीयास्थाम् ईशिशीध्वम् ईशिशीय ईशिशीवहि ईशिशीमहि सम्यक् ततः लुङः लकारः ऐशिष्ट ऐशिषाताम् ऐशिषत ऐशिष्ठाः ऐशिषाथाम् ऐशिध्वम् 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 ऐशिषि ऐशिष्वहि ऐशिष्महि लृङ्लकारे ऐशिष्यत ऐशिष्येताम् ऐशिष्यन्त ऐशिष्यथाः ऐशिष्येधाम् ऐशिष्यध्वम् ऐशिष्ये ऐशिष्यावहि ऐशिष्यामहि इति एवं रूपाणि अत्र अवगन्तव्यानि सम्यक् अग्रे धातुः भवति आस उपवेशने इति तत्र लटि लटः रूपमेकं मूले प्रदत्तम् आस्ते आसाते आसते व्याख्याता कथयति ततः अग्रे मध्यमपुरुषस्य रूपं कथयति आस्से आसाथे आध्वे आसे आस्वहे आस्महे एवं रूपाणि व्याख्याता कथयति धिजति सलोपः आध्वे आसे आस्वहे आस्महे इजादित्वाद्यभावादाः दयायासश्च इदं सूत्रं पूर्वम् अस्माभिः पठितं वर्तते कथयति आसाञ्चकर नाम एतेन आमागमः भवति इति भावः आम् प्रत्ययः भवति इति भावः तर्हि क्रियः अनुप्रयोगे आसाञ्चक्रे आसाञ्चक्राते आसाञ्चक्रिरे आसाञ्चक्राथे आसाञ्चक्रुध्वे आसां नैव आसाञ्चकृषे आसाञ्चक्राथे आसाञ्चकृध्वे चकृध्वे आसाञ्चक्रे आसाञ्चक्रुवहे आसाञ्चक्रुमहे भुवः अनुप्रयोगे आसां बभूव आसां बभूवतुः आसां बभूव आसां बभूविथ आसां बभूवथुः आसां बभूव आसां बभूव आसां बभूविव आसां बभूविम असः अनुप्रयोगे आसामास आसामासतुः आसामासुः आसामासिव नैव आसामासिथ आसामासथुः आसामास आसामास आसामासथुः नैव आसामास आसामासिव आसामासिम इति उत्तमपुरुषः इति लिट्लकारः सम्यक् लुटः रूपं व्याख्यात्रा एकं प्रदत्तम् आसिता आसितारौ आसितारः आसितासे आसितासाथे आसिताद्धे आसिताहे आसितास्वहे आसितास्महे लृटः प्रदत्तम् आशिष्यते आशिष्येते आशिष्यन्ते आशिष्यसे आशिष्येथे आशिष्यद्धे आशिष्ये आशिष्यावहे आशिष्यामहे सम्यक् ततः लोटः रूपं व्याख्यात्रा प्रदत्तम् आस्ताम् आसाताम् बहुवचने कथम् आसतां मध्यमपुरुषे आस्व मूले प्रदत्तं वर्तते पश्यन्तु आस्व कथयति सकारद्वयमत्र बोध्यम् आसाथां द्विवचने आध्वम् इति बहुवचने अस्ति तत्र कथयति धीचति सलोपः उत्तमपुरुषस्य चापि रूपाणि कथयति आसै आसावहै आसामहै ततः आस्ता इति लङ्लकारः भवति आस्ता आसाताम् आसता आस्थाः आसाताम् आध्वम् आसि आस्वहि आस्महि आसीता कः लकारः विधिलिङ्लकारः भवति आसीत आसीयाताम् आसीरन् आसिष्ट नैव आसीथाः आसीयाथाम् आसीध्वम् आसीय आसीवहि आसीमहि सम्यक् तदनन्तरं लुङ्लकारः भवति तस्य रूपं
मूले प्रदत्तं वर्तते आशिष्टा। नैव आशीलिङ्गलकारः अस्ति आदौ तु, तस्य कथं रूपाणि? आशिशिष्ट आशिषीयास्ताम् आशिषीरन् आशिषीष्ठाः आशिषीयास्थाम् आशिषीध्वम् आशिषीय आशिषीवहि आशिषीमहि। सम्यक् एवं रूपाणि भवन्ति। ततः अग्रे लुङ्लकारे आशिष्ट आशिषाताम् आशिषत आशिष्ठाः आशिषाथाम् आसिध्वम् आसिध्वम् आशिषि आशिष्वहि आशिष्महि। मूलेऽपि दत्तमस्ति। व्याख्याता कथयति आशिशिष्ट आशिषीयासम् आशिष्टेति आशिषाताम् इत्यादि। सम्यक् लृङ्लकारे रूपाणि भवन्ति। एकं रूपं दत्तमस्ति व्याख्यात्रा आशिष्यत। अन्यानि रूपाणि आशिष्यत आशिष्येताम् आशिष्यन्त आशिष्यथाः आशिष्येथाम् आशिष्यध्वम् आशिष्ये आशिष्यावहि आशिष्यामहि इति एवञ्च रूपाणि अत्र भवन्ति इत्यस्ति। अधुना अग्रिमः धातुः अत्र अस्माभिः पठनीयः वर्तते। स च एवम् आङः शासु इच्छायामिति मूले कथयति। आङः शासु इच्छायां 22,000,000 धातुः। कथयति आङः परः शासधातुः इच्छायामित्यर्थः इत्यस्ति। किमुक्तम्? आशास्ते आशासाते इत्यस्ति। आङ् पूर्वत्वं प्रायिकम् इत्युक्तं। नाम प्रायेण भवति, नाम सर्वथा न भवति इति। आङ् उपसर्गत्वेन एव इदम् उपयुज्यते इति नास्ति इति कथयति। तेन नमोवाकं प्रशास्महे इति सिद्धम्। नमोवाकं कथयति वर्चघञ् वर्चेर्घञ् इति भवेत् वस्तुतः। वचेर्घञ् इति भवेत्। किञ्चित् लेखनदोषः जातः वा इति भाति। वचेर्घञ् नाम रेफः घकारस्य उपरि भवेत्, एवं खलु। वचेः घञ् इति। अस्तु, वचेर्घञ् वाकः इति शब्दः सिद्ध्यति इति भावः। सम्यक्। नमः शब्दस्य वचनं कुर्महे इत्यर्थः। धातूनाम् अनेकार्थत्वात् आसिवद्रूपाणि नाम आसधातुवदेव अत्रापि रूपाणि अस्माभिः ज्ञेयानि इति भावः। सम्यक् इत्यस्ति। तर्हि रूपाणि एकवारं वदामः। तत्र लटि शास्ते शासाते शासते शास्ये शासाते शाध्वे, एवं खलु। शासे शास्वहे शास्महे आस् इति योजयामः चेत् आशासे आशास्वहे आशास्महे इति इच्छार्थे भवति। तत्र लिटः अनुप्रयोगे आशासाञ्चक्रे एवं भविष्यति। सद्यः वयम् उपसर्गराहित्येनैव वदन्तः स्मः। शासाञ्चक्रे शासाञ्चक्राते शासाञ्चक्रिरे शासाञ्चक्राथे शासाञ्चक्रिषे शासाञ्चक्राथे चक्रिड्वे शासाञ्चक्रे शासाञ्चक्रिवहे शासाञ्चक्रिमहे। भुवः अनुप्रयोगे शासां बभूव शासां बभूवतुः शासां बभूव शासां बभूविथ शासां बभूवथुः शासां बभूव शासां बभूव शासां बभूविव शासां बभूविम। सम्यक्। ततः असः अनुप्रयोगे शासामास शासामासतुः शासामासुः शासामासिथ शासामासथुः शासामास शासामास शासामासिव शासामासिम। सम्यक्। तदनन्तरं लुट् लकारः शासिता शासितारु शासितारः शासितासे शासितासाथे शासिताध्वे शासिताहे शासितास्वहे शासितास्महे। लृटि शासिष्यते शासिष्येते शासिष्यन्ते शासिष्यसे शासिष्येथे शासिष्यध्वे शासिष्ये शासिष्यावहे शासिष्यामहे। लोटि शास्तां शासातां शासतां शास्व शासातां शाध्वं शासै शासावहि शासामहि। लङि
अशास्ता अशासाताम् अशासता अशास्थाः अशासाथाम् अशाध्वम् अशासि अशास्वहि अशास्महि। विधिलिङ्गे शासीत शासीयातां शासीरन् शासीथाः शासीयाथां शासीध्वं शासीय शासीवहि शासीमहि। आश्रिलिङ्गे शासिशीष्ट शासिशीयास्तां शासिशीरन् शासिशीष्ठाः शासिशीयास्तां शासिशीध्वं शासिशीय शासिशीवहि शासिषीमहि। लुङ्लकारे शासिष्ट शासिषा नैव असा अशासिष्ट अशासिषाताम् अशासिषत अशासिष्ठाः अशासिषाथाम् अशासिध्वम् अशासिष्वहि अशासिष्महि। लृङि अशासिष्यत अशासिष्येताम् अशासिष्यन्त अशासिष्यथाः अशासिष्येताम् अशासिष्यध्वम् अशासिष्ये अशासिष्यावहि अशासिष्यामहि इति एवं रूपाणि एवं रीत्या अत्र रूपाणि भवन्ति। सम्यक्। तदनन्तरं अग्रे धातुः भवति वस आच्छादने इति कथयति। इत्यस्ति कश्चन विशेषः। तत्र उच्यते तत्र वस आच्छादने तत्र व्याख्याता कथयति परिधाने इत्यर्थः एवं खलु। तत्र लटः रूपमेकं दीयते किं वस्ते इत्यस्ति। तर्हि कथमन्यानि रूपाणि वस्ते वसाते वसते एवं रूपाणि। वस्से वसाथे वध्वे इति मध्यमपुरुषस्य एकवचनस्य रूपं मूले प्रदत्तं वर्तते वस्ये उत्तमपुरुषस्य प्रदत्तं वर्तते वध्वे। तत्र वध्वे इत्यत्र कथयति किं धिज इति सलोपः नाम सकारलोपः भवति। ववसे इति लिटः विषयः गतः। अस्तु लटि उत्तमपुरुषे कथं रूपाणि वसे वस्वहे वस्महे। ववसे लिटः रूपम् अस्ति। कथयति वादित्वात् एत्वाभ्यासलोपो नेति भावः। सम्यक्। अतः ववसे ववसाते ववसिरे ववसिषे ववसाथे ववसिध्वे ववसे ववसिवहे ववसिमहे इति एवं रूपाणि भवन्ति। अग्रे लुटः रूपम् उक्तं किं वसितेति कथयति अनिट्सु शब्दविकरणस्यैव वसेर्ग्रहणम् इति भावः। सम्यक्। लुग्विकरणस्य तु तत्र ग्रहणं नास्ति ऊदृदन्तैः इत्यत्र अनिट्सु परिगणितेषु धातुषु इति भावः। सम्यक्। अतः वसिष्यते वसिष्येते वसिष्यन्ते वसिष्यसे वसिष्येथे वसिष्यध्वे वसिष्ये वसिष्यावहे वसिष्यामहे। सम्यक्। ततः लोटि वस्ताम् इति व्याख्यात्र उक्तम्। परन्तु लुटः रूपाणि लुटः तु उक्तानि खलु वसिता वसितारो वसितारः वसितासे वसितासाथे वसिताध्वे वसिताहे वसितास्वहे वसितास्महे लुटः अपि उक्तानि वसिष्यते वसिष्यते वसिष्यन्ते वसिष्यसे वसिष्येथे वसिष्यध्वे वसिष्ये वसिष्यावहे वसिष्यामहे। आम् अग्रे लुटः भवति वस्ताम् इति एकं रूपं व्याख्यात्रा प्रदत्तम्। अन्यानि कथम् आम् वस्तां वसातां वसतां वस्व किं वस्व वसातां वध्वं वसै वधावहि वसामहि। लङि अवस्था इति व्याख्यात्र उक्तम् एकं रूपम् अवसाताम् अवसत अवसथाः अवसाथाम् अवध्वम् अवसि अवस्वहि अवस्महि। लिङः रूपं दत्तं वसीता एवं खलु। आच्छादने अयं धातुः अस्ति अर्थे इत्यपि न विस्मर्तव्यम्। वसीत वसीयातां वसीरन् वसीथाः वसीयाथां वसीध्वं वसीय वसीवहि वसीमहि। सम्यक्। आशीलिङ्गि वसिशीष्ट वसिषीयास्तां वसिषीरन् वसिशीष्ठाः वसिषीयास्थां वसिषीध्वं वसिषीय वसिषीवहि वसिषीमहि। लुङः एकं रूपं कथयति अवशिष्टा अवशिषाताम् अवशिषत अवशिष्ठाः अवशिषाथाम् अवसिध्वम् अवशिषि अवशिष्वहि अवशिष्महि। सम्यक्। ततः लृङ्लकारस्य एकं रूपम् उक्तम् अवशिष्यत। अग्रे अवशिष्येताम् अवशिष्यन्त अवशिष्यथाः अवशिष्येताम् अवशिष्यध्वम् अवशिष्ये अवशिष्यावहि अवशिष्यामहि।
एवं खलु। ततः अग्रे रूपं भवति कसिगतीति इत्यस्ति। कसिगतिशासनयोः इत्युच्यते। सम्यक्। वसधातुवत् नाम अस्यापि रूपाणि वसधातुवदेव भवन्ति इति भावः। इदित्वा नुमिति विशेषः इति एवं खलु। कंस्ते कंसाते कंसते पश्यन्तु एवं रूपाणि अत्र भविष्यन्ति। मध्यमपुरुषे कंसे गतिशासनयोः इत्युक्तं खलु। कंसे कंसाथे कंध्वे कंसे कंस्वहे कंस्महे। सम्यक्। अग्रे कः लकारः भवति? लिट् लकारः। तत्र कथं रूपाणि? आम्। चकंसे चकंसाते चकंसिरे चकंसिषे चकंसाथे चकंसिध्वे चकंसे चकंसिवहे चकंसिमहे। लुटि कंसिता कंसितारौ कंसितारः कंसितासे कंसितासाथे कंसिताध्वे कंसिताहे कंसितास्वहे कंसितास्महे। लृटि कंसिष्यते कंसिष्येते कंसिष्यन्ते कंसिष्यसे कंसिष्येथे कंसिष्यध्वे कंसिष्ये कंसिष्यावहे कंसिष्यामहे। लोटि कंस्तां कंसातां कंसतां कंस्व कंसाथां कंध्वं कंसै कंसावहै कंसामहै। लङि अकंस्ता अकंसाताम् अकंसता अकंस्थाः अकंसाथाम् अकन्ध्वम् अकंसि अकंस्वहि अकंस्महि। विधिलिङि कंसीता कंसीयातां कंसीरन् कंसीथाः कंसीयाथां कंसीध्वं कंसीय कंसीवहि कंसीमहि। आशीलिङि कंसिशीष्ट कंसिशीयास्तां कंसिशीरन् कंसिशीष्ठाः कंसिशीयास्थां कंसिशीध्वं कंसिशीय कंसिशीवहि कंसिशीमहि। लुङि अकंसिष्ट अकंसिषाताम् अकंसिषत अकंसिष्ठाः अकंसिषाथाम् अकंसिध्वम् अकंसिषि अकंसिष्वहि अकंसिष्महि। लृङ् लकारे अकंसिष्यत अकंसिष्येताम् अकंसिष्यन्त अकंसिष्यथाः अकंसिष्येथाम् अकंसिष्यध्वम् अकंसिष्ये अकंसिष्यावहि अकंसिष्यामहि इति एवं रीत्या अत्र रूपाणि अन्यान्यपि ज्ञेयानि। अयम् अनिदित् इत्येके नाम न इदित् अनिदित् इत्येके। केषाञ्चन मते अयम् इदित् नास्ति इति धातुः। तेषां मते कस्ते कसाते कसते इत्यादीनि रूपाणि भविष्यन्ति। सम्यक्। तालव्यान्तोऽप्यनिदित् एवं खलु। तालव्यान्तः नाम तालव्योष्मान्त इत्यर्थः। अर्थात् कष कष तत्र कष्टे कषाते कषते इत्येवं रूपाणि भविष्यन्ति खलु। वा न वा इति कश्चन विशेषः। कष्टे कषाते कषते कक्षे कषाते कड्वे इत्यादीनि रूपाणि तेषां मते ये इत्थमत्र अङ्गीकुर्वन्ति इति भावः। कक्षे कड्वे इति व्याख्याता अस्ति। कष्टे व्रश्चप्रचति शस्य शः ष्टुत्वं कक्षे शस्य शः शस्य षडोः कः सीति कः षत्वं कड्वे इत्यपि तेषामेव मते नाम इतरेषां मते इति भावः। कड्वे शस्य शः तस्य जष्ट्वेन डः घस्य ष्टुत्वेन डः ढः इति भावः। तेषां मते इत्थं तत्र रूपेषु कश्चन भेदः भवति तावदेव इत्युच्यते। सम्यक्। इति कश्चन विशेषः कंसि गतिशासनयोः इति धातुगतः भवति। सम्यक्। इतः अग्रे वयम् अग्रिमे पाठे पठिष्यामः। अद्यतनपाठः तावत् अत्रैव अस्माभिः उपसंहृतिं प्रति नीयते। सम्यक्। आम् मङ्गलं कुर्मः। श्रौत्रार्हन्ति चणैर्पुण्यैर्महर्षिभिरहर्दिवं
तोष्टुय्यमानोऽप्यगुणो विभुर्विजयतेतरां पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। एवञ्च अदादिप्रकरणस्यास्य अस्माकं क्रमे एषः चतुर्थः पाठः सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः।